नमो नमः मित्राणि, अहमस्मि गणेशः PSS के किंचित् यूट्यूब पक्षतः भवतां च सर्वेषां हार्दं स्वागतं करोमि। मित्राणि आगच्छन्तु, अद्य वयं UGC नेट् संस्कृत 25 कड् डिसेम्बर् मासस्य द्वितीयप्रश्नपत्रस्य समाधानं कुर्मः। BSS के किंचित् यूट्यूब चैनल मध्ये यदि नवागताः सन्ति अवश्यमेव अस्माकं चैनल सब्स्क्राइब कुर्वन्तु। मम उत्साहवर्धनार्थं वीडियो लाइक कुर्वन्तु, मित्राणां सकाशात् अपि यदि लाभाय भवति शेयर कुर्वन्तु, या कापि शङ्का अस्ति चेत् कमेंट कुर्वन्तु। अस्माकं टेलिग्राम चैनल लिंक अस्ति डिस्क्रिप्शन मध्ये, तत्र यदि इच्छन्ति जॉइन कर्तुमपि शक्नुवन्ति। अस्तु, तर्हि पश्यामः। प्रथमः प्रश्नः अस्ति अयं प्रश्नः। इदानीं तु प्रश्नपत्रं द्वयमेव भवति UGC नेट् मध्ये, परन्तु पूर्वे एव प्रश्नपत्रत्रयम् आसीत् एव। अस्तु, तर्हि सिलेबस् तु सेम् अस्ति। प्रथमः प्रश्नः अस्ति नासत्य इति कस्य नाम? नासत्य इति कस्य नाम? द्याव्या पृथिव्याः, बि इंद्र वरुणयोः, सी अश्विनौ, ति इंद्र अग्न्यः। तर्हि नासत्य अस्ति अश्विनौ। जुग्म देवता अपरनामानि अपि अश्विनौ, नासत्य, दस्रा, दीवनपताः, नरा, मधुजुबाः एवं सन्ति। तर्हि नासत्य इति अश्विनोः नाम अस्ति। जुग्मदेवता अश्विनीकुमारः देववैद्यः। तथैव द्वितीय प्रश्नः चन्द्ररथः का वर्तते? चन्द्ररथः का वर्तते? नदी, उर्वशी, उषा, यमी। तर्हि समीचीनः विकल्पः अस्ति उषा अस्ति। तर्हि उषादेव्याः विशेषणानि अपि सन्ति। उषस्, मघवी, ऋतुवारी, पुराणी, जुवती, सुभगा, विश्वावरा एवं सन्ति एव। तृतीय प्रश्न ऋग्वेदे कति मंडलानि सन्ति? सर्वे जानन्ति एव। ऋग्वेदे कति मंडलानि? 9, 20, 10, 12। तर्हि 10 मंडलानि भवन्ति। अनन्तरं प्रश्नः आगच्छति, चतुर्थः प्रश्नः। पश्यन्तु, कपर्दी देवः कः? कपर्दी देवः कः? ऑप्शन ए अग्नि, बी वरुणः, सी रुद्र, डी बृहस्पति। कर्पदी देवः कः? समीचीनं विकल्पः अस्ति रुद्रः। रुद्रः नाम शिवः। एतस्य अन्यानि विशेषणानि अपि सन्ति, यथा रुद्रः, सर्वः, भवः, शिव, पशुपतिः, त्रयंबक। अग्रे गच्छामः। पंचम प्रश्न अस्ति जैमिनीय शाखा कस्य वेदस्य? ऋग्वेदस्य, यजुर्वेदस्य, सामवेदस्य, अथर्ववेदस्य। जैमिनीय शाखा तो सामवेदस्य शाखा अस्ति। ऑप्शन सी समीचीनम्। नक्षत्र संपातः गणनया केन वेदकालः निर्धार्यते? नक्षत्र संपात गणनया केन वेदकाल निर्धार्यते? ऑप्शन ए मैक्स मुलर, बी वेबर, सी बाल गंगाधर तिलक,
डी ये कवि। समीचीनमेव। बालगंगाधर तिलक। वेदस्य कालः विषये अपि प्रश्नः आगच्छति। कस्य मतानुसारं वेदस्य रचनाकालः कः इति ऋग्वेदस्य रचनाकालः विषये जिज्ञासा करोति। तर्हि मैक्स् मुलर् हजारेतः आरभ्य 1200 BC मध्ये, एवर् महोदयः 1200 1500 ईसा पूर्व, तथैव 4500 6000 ईसा पूर्व बालगंगाधर तिलक। तथैव जाकबी यदि पश्यामः, जाकबी महोदयस्य अपि समानः भवति 4500 तः आरभ्य, तथैव 2500 ईसा पूर्व मध्ये एव भवति। अग्रे गच्छामः। सप्तम प्रश्न अस्ति, पश्यन्तु। निरुक्त ग्रंथे कांड संख्या वर्तते। निरुक्त ग्रंथे कांड संख्या वर्तते। ऑप्शन ए 14, ऑप्शन बी 12, ऑप्शन सी 5, ऑप्शन डी 3। तर्हि त्रीणि काण्डानि सन्ति। त्रीणि काण्डानि सन्ति। निरुक्त ग्रंथे त्रीणि काण्डानि सन्ति। अस्तु, यास्कस्य निरुक्त ग्रन्थः अस्ति। यथा प्रथम काण्ड अस्ति नैघण्टुक काण्ड, द्वितीय नैगम काण्ड, तृतीय तु दैवत काण्ड। प्रथम काण्डस्य नाम अस्ति नैघण्टुक, द्वितीय नैगम, तृतीय दैवत काण्ड। त्रीणि काण्डानि सन्ति। अष्टम प्रश्न, आघातागच्छा इति पठ्यते। आघातागच्छा इति पठ्यते इन्द्रसूक्ते, वरुणसूक्ते, विश्वामित्रनदी संवाद सूक्ते, यमा-यमी संवाद सूक्ते। समीचीनमेव। वेरी वेरी इंपोर्टेंट प्रश्न। तमसा मा ज्योतिर्गमय, असत् मा सद्गमय, तमसः मा ज्योतिर्गमय, तमसः मा ज्योतिर्गमय इति कुत्र उच्यते? ऋग्वेदे, वि बृहदारण्यके, सी अथर्ववेदे, डी संविधाने। तर्हि बृहदारण्यके तमसा मा ज्योतिर्गमय। तथैव दशम प्रश्न अस्ति, मेलनं भवति। शर्मापणि संवादः कुत्र वर्तते? ऋग्वेदस्य दशम मण्डले। स्वाध्यात्मा प्रमादः तैत्तिरीय उपनिषद शिक्षावली। तथैव कल्प अस्ति, वेदपुरुषस्य हस्त अस्ति। तथैव आत्मनस्तु कामाय सर्वं प्रियं भवति। आत्मनस्तु कामाय सर्वप्रियं भवति भविष्यति बृहदारण्यक उपनिषद। अस्तु, एवं भवति। पश्यन्तु, स्क्रीन्शाट् अपि नेतुं शक्नुवन्ति। जूम् अपि कृतं मित्राणि। एव प्रश्नः आगच्छति, पश्यन्तु। 50 प्रश्नाः सन्ति, शीघ्रमेव समापयामः, चिन्ता मास्तु। एकादश प्रश्नः अस्ति, पश्यन्तु। यज्ञ श्रुतः यज्ञ स्वरूपेण स्तूयते। स्तुतो यज्ञ स्वरूपेण स्तूयते। ऑप्शन ए गंगा, ऑप्शन बी गोदावरी, सी विष्णु, डी वरुणः। तर्हि श्रुतः यज्ञ रूपेण स्तूयते कः? ऑप्शन सी विष्णु।
विष्णु वा। अस्तु, अनन्तरं प्रश्नः 12 प्रश्न। अथर्ववेदस्य ब्राह्मणं किम् अस्ति? अथर्ववेदस्य ब्राह्मणं किम् अस्ति? ऑप्शन ए शतपथ ब्राह्मण, ऑप्शन बी गौपथ ब्राह्मण, सी ताण्ड्य ब्राह्मण, डी ऐतरेय ब्राह्मण। तर्हि अथर्ववेदस्य एक एव ब्राह्मणग्रन्थः अस्ति, गौपथ ब्राह्मण। अस्तु, ऑप्शन बी समीचीनमेव। तदेव प्रश्नः पश्यन्तु। 13 प्रश्नः। कृष्ण यजुर्वेदेन सम्बन्धः अस्ति। कस्य सम्बन्धः अस्ति कृष्ण यजुर्वेदेन सह? छान्दोग्य उपनिषदस्य, बी कठोपनिषद, सी ऐतरेय उपनिषद, ईशावास्य उपनिषद। तर्हि कृष्ण यजुर्वेदेन सह सम्बन्धः कठोपनिषद। तदेव प्रश्न पश्यन्तु। 14 प्रश्नः अस्ति। तर्कभाषा इति ग्रन्थतः तर्कभाषानुसारं कारणं त्रिविधम्: समवायि असमवायि निमित्तं, समवायि संयुक्त समवायि निमित्त भेदात्, संयोगः संयुक्त निमित्त भेदात्, सहकारी तदात्म्यः समवायि भेदात्। तर्हि तर्कभाषानुसारं कारणं समवायि असमवायि निमित्त भेदात्। अस्तु, ऑप्शन ई समीचीनमेव। 15 प्रश्नः अस्ति। ड्यास् वाक्यं भवति? अयं प्रश्नः अपि तर्कभाषातः। ड्यास् वाक्यं भवति? ध्वनिसमूह, ऑप्शन ए, ऑप्शन बी साकाङ्क्षापदसमूह, डी शब्दसमूह, सी शब्दसमूह, डी वर्णसमूह। तर्हि साकाङ्क्षापदसमूह वाक्यं भवति तर्कभाषादृष्ट्या। ऑप्शन बी समीचीनम्। 16 प्रश्न पश्यामः। प्रश्न अस्ति कीदृशः तर्कभाषा सम्मत अपवर्गः? तर्कभाषा दृष्ट्या अपवर्गः नाम किम्? ऑप्शन ए दुःखस्य आत्यन्तिक निवृत्ति, ऑप्शन बी दुःखस्य एकान्तिक निवृत्ति, सी ब्रह्म सायुज्यम, डी सर्गात्मकम्। तर्हि समीचीनमेव। दुःखस्य आत्यन्तिकी निवृत्ति एव तर्कभाषा सम्मत अपवर्गः। ऑप्शन ए दुःखस्य आत्यन्तिकी निवृत्तिः एव अपवर्गः इति उच्यते तर्कभाषा दृष्ट्या। तदेव 17 प्रश्न। उपमिति ज्ञानं कथं जायते? उपमिति ज्ञानं कथं जायते? ऑप्शन ए व्याप्ति ज्ञानात्, बी इंद्रिय सन्निकर्षात्, सी सादृश्यात्, डी पदज्ञानात्। तर्हि सादृश्यात् उपमिति ज्ञायते। अयं प्रश्नः अस्ति अस्माकं तर्कसङ्ग्रहतः एव। 18 प्रश्न। तर्कभाषानुसारं किम् अस्ति नवमद्रव्यं? पश्यन्तु, नवद्रव्याणि सन्ति। तर्कभाषा दृष्ट्या एव नवद्रव्याणि सन्ति। प्रश्नः अस्ति यः नवमक्रमे आगच्छति तस्य द्रव्यस्य नाम किम् अस्ति इति जिज्ञासा। तर्हि नवद्रव्याणि सन्ति: पृथिवी, जल, तेज, वायु, आकाश, कालः, दिक्, आत्मा, मनः। एतानि नवद्रव्याणि सन्ति। तथैव सप्तपदार्थाः सन्ति तत्र तर्कभाषा दृष्ट्या: द्रव्य, गुण, कर्म, सामान्य, विशेष, समवाय, अभाव। सप्तपदार्थाः सन्ति। तदेव 24 गुणाः अपि सन्ति तत्र: रूप, रस, गन्धः इत्यादयः। अस्तु, तर्हि नवद्रव्या नाम पृथिवी, जल, तेज, वायु, आकाश, काल, दिक्, आत्मा, मनः। नवम क्रमः कः? नवम क्रमः कः?
नवम द्रव्य अस्ति तर्हि जीव जगत् दिक् मनः इति तत्र स्पष्टमस्ति, नास्ति एव मनः। तर्हि नवमः कः? मनः। अस्तु, मनः अन्तिम नवम क्रम आगच्छति। तर्हि विकल्पेषु नवमः यत् द्रव्यमस्ति तस्य नाम नास्ति एव। अस्तु, मनो भवेत्। ऊनविंशति प्रश्न, तर्कभाषायां कति प्रमाणानि सन्ति? तर्कभाषायां कति प्रमाणानि सन्ति इति जिज्ञासा अस्ति। पश्यन्तु, 2 त्रीणि 4 7। तर्हि तर्कभाषायां 4 प्रमाणानि सन्ति। तदेव प्रश्नः अस्ति, साङ्ख्यकारिकायां कीदृशाः गुणाः? साङ्ख्यकारिकायां कीदृशाः गुणाः? इष्टनिष्ठ उभयात्मकाः, प्रकाश प्रवृत्ति नियमार्थाः, सुख दुःख रागात्मकाः, विषादात्मकाः। तर्हि साङ्ख्यकारिकायाः कारिकायां कीदृशाः गुणाः एव सन्ति? ऑप्शन बी, प्रकाश प्रवृत्ति नियमार्थाः। समीचीनः। अनन्तरं प्रश्नः आगच्छति, एकविंशति। पश्यन्तु, साङ्ख्यकारिकायां कीदृशं कैवल्यं प्राप्यते? कीदृशं कैवल्यं प्राप्यते साङ्ख्यदृष्ट्या? आत्यन्तिक दुःखनिवृत्ति, वि एकान्तिक दुःखनिवृत्ति, सी सुख अभिव्यक्तिः, डी एकान्तिक आत्यन्तिक दुःखनिवृत्ति। तर्हि साङ्ख्यकारिकां दृष्ट्या एव कैवल्यं भवति। ऑप्शन डी, एकान्तिक आत्यन्तिक दुःखनिवृत्ति। अस्तु, तदेव प्रश्नः अस्ति, साङ्ख्यकारिकायां ज्ञानं कस्य धर्मः? साङ्ख्यकारिकायां ज्ञानः कस्य धर्ममस्ति? प्रश्नः। ऑप्शन ए, अहङ्कारस्य, बी प्रकृतेः, सी पुरुषस्य, डी बुद्धेः। तर्हि साङ्ख्यकारिकायां ज्ञानः बुद्धेः धर्मः अस्ति। ऑप्शन डी। त्रयोविंशति, वेदान्तसारे अज्ञानस्य कतिविधा शक्तिः? अज्ञानस्य कतिविधा शक्तिः? ऑप्शन ए द्विविधा, बी त्रिविधा, सी चतुर्धा, डी पंचधा। तर्हि समीचीनमेव, द्विविधा शक्ति अज्ञानस्य। अस्तु, आवरण विक्षेपश्च इति। आवरण विक्षेप, जो आवरण कहते हैं ना, रोजू में सर्प की जो संभावना रोजू में, और जो विक्षेप शक्ति है ना, वो रोजू में सर्प की मानना, रोजू को सांप की मानना, और जो आवरण शक्ति है, रोजू में सर्प की संभावना करना, ये जो आवरण, 2 शक्ति है अज्ञान का। ठीक है, आवरण और विक्षेप। वेदांत सार अनिवर्चनीयं किम् इति जिज्ञासा अस्ति। ईश्वरः, जीवः, जगत्, ब्रह्म। तर्हि अनिवर्चनीयं किं भवति? ऑप्शन डी, ब्रह्म। ब्रह्म एव।
तदेव पञ्चविंशति प्रश्नः अस्ति वेदान्तसारे लिङ्गशरीरस्य कति अवयवाः। वेदान्तसारे लिङ्गशरीरस्य कति अवयवाः 13 15 17 19 तर्हि अवयवाः सन्ति 17 वेदान्तसारे। यथा पंच ज्ञानेन्द्रिय पंच कर्मेन्द्रिय पंच वायुः बुद्धि मनश्च। लिंग शरीरस्य अपर नाम अपि भवति सूक्ष्म शरीर। अस्तु सूक्ष्म शरीर तो पंच ज्ञानेन्द्रिय पंच कर्मेन्द्रिय पंच वायु बुद्धि मनः 5 5 5 15 बुद्धि 16 और मन ये 17 अवयवाः सन्ति। अस्तु षड्विंशति प्रश्नः अस्ति किमस्ति पश्यामः। व्याकरण अस्ति कर्मणा जम अभिप्रेति ड्यास् इत्यत्र किं कारकम्। इत्यत्र किं कारकम् कर्मणा जम अभिप्रेति इति। ऑप्शन ए कर्म, बी करण, सी संप्रदान, डी अधिकरण। तर्हि कर्मणा जम अभिप्रेति सः किं भवति। कर्मणा जम अभिप्रेति संप्रदानम्। अस्तु 27 प्रश्न निर्मखिकम् अस्य पदस्य लौकिक विग्रह कथं भवति। निर्मखिकम् ऑप्शन ए निर्मखिका अम, बी मखिका टानिर, मखिका सोनिर, मखिका आमनिर। निर्मखिकम् समीचीनम् ऑप्शन डी मखिका आमनिर। तदेव 28 पाणिनि मते मुनि शब्दस्य का संज्ञा भवति। पाणिनि मते बुद्धि किं मुनि शब्दस्य का संज्ञा भवति। ऑप्शन नदी, ऑप्शन बी घी, ऑप्शन सी टी, ऑप्शन डी अप्रोक्तः। तर्हि ऑप्शन बी यू से घी असखी। अस्तु ऑप्शन बी अच अन्त्यादि टी युस्त्राक्ष्यो नदी अप्रोक्तम् एकार प्रत्ययः। तथैव प्रश्नः अनन्तरम् आगच्छति 29 समासशास्त्रे प्रथमा निर्दिष्टं किं भवति। प्रश्न बहुवारं मया दृष्टं। समासशास्त्रे प्रथमा निर्दिष्टं किं भवति। उपसर्ग, बी अव्ययम्, सी उपसर्जनम्, डी प्रातिपदिकम्। उपसर्जनं भवति। अनन्तरं प्रश्न 30 प्रश्न पश्यन्तु गुणसंज्ञा विधायकं सूत्रं किम्। गुणसंज्ञा विधायकं सूत्रं वृद्धिरेचि अकोशवर्णे दीर्घः आद्गुण अदय गुणः। तर्हि अत् ए गुणः। अस्तु अत् ए गुणः। कदा कदा प्रश्न भवति गुणसंज्ञकः वर्णाः के सन्ति, वृद्धिसंज्ञकवर्णाः के सन्ति। अदेय गुणः अत् ए गुणः ओ ए ओ है ना। ओ ए 3 वर्ण ओ ए ओ क्या कहते हैं गुण संज्ञा अतेय गुणः अदेय गुणः। ठीक है। और वृद्धि वृद्धि रादेच वृद्धि राद एच आ ओई
और ओ, है ना, ओ ये वृद्धि संज्ञक वर्ण। ठीक है, तर्हि प्रश्नः अस्ति गुणसंज्ञा विधायकं सूत्रम् अदै गुणः। 31 प्रश्न, ग्राम गच्छात् तृणं स्पृशति इत्यत्र द्वितीयविधायकं सूत्रं किं? ग्रामं गच्छन् तृणं स्पृशति, अकथितं च स्पृहेप्सितः कर्तुरीप्सितं कर्म तथा युक्ता च निप्सितम्। समीचीनमेव, तथा युक्ता च निप्सितम्। तथैव प्रश्नः अस्ति दियोमुनम्, दियोमुनम् इत्यत्र कः समासः? ऑप्शन ए दिगु, ऑप्शन बी द्वंद्व, ऑप्शन सी अव्ययीभाव, डी तत्पुरुष। तर्हि दियोमुनम् तु भवति अव्ययीभाव समासः। मेलनं कुर्मः। अधस्थं जुग्मनं समीचीनं तालिकां चिनुत। हल अन्तरा किं भवति? संयोगः भवति। विशेष विनुक्तं विनिर्मुक्तं, विशेष संज्ञा विनिर्मुक्तं, केवल समासः भवति। प्रायेण अन्य पदार्थ प्रधान, बहुव्रीहि समासः भवति। तथैव जटाभितापसः इतभूत लक्षणे। अनन्तरं प्रश्नः आगच्छति भूतः बलिः इत्यत्र समासः केन सूत्रेण विधीयते? भूतबली इत्यत्र समासः केन सूत्रेण विधीयते? ए कर्तृकरणे कृताबहुलं, बी चतुर्थी तदार्थे बलि हित सुख रक्षिते, सी पंचमी भयन, डी सप्तमी शोण्टे। तर्हि ऑप्शन बी चतुर्थी तदार्थे तदार्थ बलि हित सुख रक्षिते, ऑप्शन बी समीचीनम्। 35 पंचत्रिंशत् क्रियायां स्वतन्त्रेण विवक्षित अर्थः कः स्यात्? क्रियायां स्वतन्त्रेण विवक्षित अर्थः कः स्यात्? ऑप्शन ए कर्म, ऑप्शन बी करण, सी कर्ता, डी अधिकरणम्। तर्हि कर्ता। पश्यन्तु, भाषा विज्ञाने बलाघातस्य भेदाः सन्ति। बलाघातस्य असराघातः अपि उच्यते। 4 7 10 12, तर्हि 4 बलाघातस्य भेदाः सन्ति। यथा ध्वनिगत बलाघात, अक्षरगत बलाघात, पदगत बलाघात, वाक्यगत बलाघात। बलाघात स्वराघातः अपि उच्यते। तदेव अर्थबोधस्य कति प्रमुख साधनानि? अर्थबोधस्य कति प्रमुख साधनानि? 7, 9, 11, 13। तर्हि समीचीनमेव, अर्थबोधस्य साधनानि सन्ति। 9। अस्तु, अतादृशी गणीभूत व्यंग्ये किं काव्यम्? अतादृशी गुणीभूत व्यंग्ये किं काव्यं भवति? उत्तमं काव्यम्, उत्तमोत्तमम्, ऑप्शन ए उत्तम, मध्यम, अधम। तर्हि मध्यम काव्य भवति। अतादृशी गुणीभूत व्यंग्य तु अस्माकं काव्यप्रकाशे अस्ति एव, मन्मथकृतः।
अग्रे सरामः। इत्यपि प्रश्नः आसन् भो, मया न दृष्टम्। अस्तु, तर्हि 39 प्रश्नः अस्ति, पश्यन्तु। अधः निर्दिष्टेषु साध्यवसनलक्षणायाः उदाहरणं किं भवति? अधः निर्दिष्टेषु साध्यवसनलक्षणायाः उदाहरणं किं भवति? गंगायां घश कुन्ता प्रविशन्ति, गौरवायं गौरवाहिकः, तर्हि किं भवति? गंगायां घश। ऑप्शन ए समीचीनम्। तदेव 40 प्रश्न पश्यन्तु। व्यायोगे नायकः कीदृश भवति? कीदृश नायक व्यायोगे भवति? नाटके तु धीरोदात्तः भवति, धीरोदात्तः, मनसि स्थापयन्तु। प्रकरणे धीरप्रशान्त, नाटके नायको भवति, प्रकरण। अस्तु, नाटके धीरोदात्त, प्रकरणे धीरप्रशान्त, व्यायोगे इति जिज्ञासा अस्ति वा? ऑप्शन सी, धीरोदत्तः व्यायोगे भवति। अस्तु, तर्हि नाटके धीरोदत्त धीरप्रशान्त, प्रकरणे धीरशान्त वा प्रशान्त, धीरोदत्त तु व्यायोगे। 41 प्रश्न, मूर्छाकटिकं कस्य रूपकस्य उदाहरणमस्ति? मूर्छाकटिकं नाटकस्य प्रकरणस्य डिम्बस्य विद्या, तर्हि मूर्छाकटिकं प्रकरणमस्ति, शूद्रकविरचित मूर्छाकटिकम्। रुद्ररसस्य स्थायी भावः कः? रुद्ररसस्य स्थायी भावः उत्साह, भयं, जुगुप्सा, क्रोधः। क्रोधः अस्ति रुद्ररसस्य। तदेव फलित्री भट्टनायकस्य भुक्तिवादः कस्य मतस्य अनुकूलः? भुक्तिवादः मीमांसामतस्य, सांख्यमतस्य, न्यायमतस्य, वेदान्त सांख्यमतस्य। समीचीनम्, ऑप्शन बी। इम्पोर्टेंट प्रश्न, मल्लिनाथेन काव्यस्य अष्टम सर्गस्य पर्यन्तमेव व्याख्यानं रचितं। मल्लिनाथ कस्य काव्यस्य? रघुवंशस्य, किरातार्जुनस्य, कुमारसम्भवस्य, नैषधीयचरितस्य। तर्हि ऑप्शन सी एव, कुमारसम्भवस्य। अष्टम सर्ग यावदेव मल्लिनाथेन टीका लिखितम्। लक्ष्मी चाञ्चल्यम् अस्मिन् उपवर्णितम् अस्ति। कुत्र उपवर्णितम् अस्ति लक्ष्मी चञ्चला इति? शाकुन्तले, कादम्बर्या, हर्षचरिते, रघुवंशे। कादम्बर्या। तदेव वीररसप्रधानं नाटकमिदं स्वप्नवासवदत्तं वेणीसहरं मालावती माधवं नागानन्दम्। तर्हि वीररसप्रधानं तु वेणीसहरं भट्टनारायणेन कृतः। 47 एनः कविनाम् इह चक्रवर्ती इति वदन्ति। विपश्चितः एनं कविनाम् इह चक्रवर्ती इति वदन्ति विपश्चितः कालिदास, श्रीहर्ष, वाल्मीकि, बाणः। बाणः
ऑप्शन डी समीचीनम्। अनन्तरं प्रश्न 48 प्रश्नः अस्ति, पश्यन्तु। केवलं मेलनं कुर्मः। द्वाविंशतिः सर्गात्मकः अस्ति। द्वाविंशतिः नैषधीयचरितमस्ति वा? हा, अस्ति। विंशति सर्गात्मकं शिशुपालवधमाघ विरचितः। एकोनविंशति, ऊनविंशति, एकोनविंशति रघुवंशम्। अष्टादश सर्गात्मकं किरातार्जुनीयं भारवेः। अस्तु, लाइक कुर्वन्तु भोः। तदेव भवभूति महाकाव्येः इमां निसर्ग लतारंगिणी इति वदन्ति। स्रग्धरा मन्द्राक्रान्ता शिखरिणी वसन्तिलता शिखरिणी। अन्तिम प्रश्न अद्यतम नास्ति, अद्यतनः अन्तिम प्रश्न। सरस्वती श्रुति महती मह्यताम् इति केन उक्तम्? तर्हि वाल्मीकिना, भवभूतिना, कालिदासेन अस्माकम् अभिज्ञानशाकुन्तले अस्ति एव। अस्तु मित्राणि, एतावत्पर्यन्तम् अद्य आलोचना भवतु। यूजीसी नेट पुरातनं प्रश्नपत्राणां लाटेस्ट परीक्षा यावतेव अवश्यमेव आलोचना कुर्मः। अस्तु, चिन्ता मास्तु। धन्यवादाः, नमस्काराः, शुभरात्रि, शुभं भूयात्। जयतु संस्कृतं, जयतु भारतं, वन्दे संस्कृतमातरं। जय जगन्नाथ, जय माता।